सुबुद्धि। श्रद्धा शतां कुलजन प्रभवस्य लज्जां तां त्वां नतास्म परिपालय देवि विश्वम्। ॐ श्री हनुमते नमः। पुनः हाथ में पुष्प लेकर के श्री राधा माधव सरकार का हरि ओम। वंशी विभूषित करा नवनीरिदाभात् पीताम्बरादरुडवीम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखा दरविन्दुनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहे।